वन्दे वन्दारुमन्दारमिन्दिरानन्दकन्दलं आमन्दनन्दसन्दोहबन्धुरं सिन्दुराननम् अङ्गं हरेः पुलकभूषणमाश्रयन्तीं भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृता किल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमपात्रप्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदविभ्रमधानदक्षा मानन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्धं मिन्दीवरोदरसहोदरमिन्दिरायाः अमिलिताक्ष मधिगम्य मुदा मुकुन्दं मानन्दकन्दमनिमेषमनङ्गतन्त्रम् ईशन्निषीदतु मयि क्षणमीक्षणार्धं मिन्दीवरोदरसहोदरमिन्दिरायाः आकेकरस्थिरकनीकपद्मनेत्रं भूत्यै भवेन्मयभुजङ्गशयाङ्गनायाः कालाम्बुदाळिललितारसिकैटभारे धारार्धरे स्फुरति या तटिधङ्गने वा मातः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः बाह्यन्तरे मुरजितश्रितकौस्तुभेयाम् आरावलीव हरिनीलमयी विभातीं कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः प्राप्तं पदं प्रदमतत्खलु यः प्रभावात् माङ्गल्यभाजि मधुमर्धनि मन्मथेनां मय्यापतेद्दिह मन्दरमीक्षणार्धं मन्दालसञ्चमकरालयकन्यकायाः उद्याधयानुपवनो द्रविणाम्बुधारा मस्मिन्न किञ्चन विषङ्गशिशौ विषण्णे दुष्कर्मगर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि नर ययार्धदयार्द्रदुष्टा श्रीविष्टपदं सुलभं भजन्ते दृष्टिप्रकुष्ठ कमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करवीष्टरायाः गीर्देवदेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु सुसंस्थिताया या तस्मै नमस्त्रिभुवनैकगुणोस्तरुण्ये श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतभद्रनिकेतनायै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु साङ्गायुधवल्लभायै
नमोऽस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णोरुरसिस्थितायै नमोऽस्तु लक्ष्मै कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु कन्त्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवादिभिरर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यधानि निरतानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मा वेम मातरनि शङ्करयन्तु मान्ये यत्कटाक्षसमुपासनादिभिः सेवकस्य सकलार्धसम्पदः संतनोचि वचनाङ्गमानसैः स्त्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवळतारां शुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम् दिग्गन्तिभिः कनककुम्भमुखावसृष्टः सर्वाहिनी विमलचालुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेषलोकनाद गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मम किञ्चनानां प्रथमं पात्रमकृत्रिमं ध्यायाय बिल्वाटिनी मध्यलसः सरोजे सहस्रपत्रे सुखसन्निविष्टाम् अष्टापदाम्बोरुहपाणिपद्मां सुवर्णवर्णां प्रणमामि लक्ष्मीं कमलासनपाणिललाटे लिखितामक्षरपङ्क्तिमस्य जन्तोः परमार्जय मातरङ्घ्रिनाथे धनिकद्वारनिवासदुःखदोग्रीम् अम्बोरुहां जन्मगृहां भवन्त्यां वक्षस्थलां भर्तृगृहां मुरारेः कारुण्यतः कल्पय पद्मवासे लीलागृहां मे हृदयारविन्दं स्तुवन्ति ये स्तुतिभिरमाभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणादिका गुरुतरभाग्यभाजिनो भवन्ति ते बुधभाविताशयाः कनकदारास्तवनं यश्चङ्कराचार्यनिर्मितं त्रिसन्ध्यः पठेन्नित्यं स कुबेरसमो भवेत्।